नेत्राग्निसन्दग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कज कण्ठाधकटिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिनिभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिनिभेदिनी आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिनिभेदिनी सहस्राराभुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचित् षट्चक्रोपरि संस्थिता।